വ്യാപാരാണാം കൃതിം വിഹായ ധാത്വോർസത്വം ഖണ്ഡദേവ മതി. അപ്പം കൃതേः तु സർവേഷാം മതി, തേഷാം സർവേഷാം മീമാംസകാനാം മതി തിങ്ങർത്ഥത്വം. एवञ्च तत्सर्वं खण्डयितुम् अत्र उच्यते भूषणसारे. अथ दर्शनान्तरीयरीत्या व्यापारस्य धात्वर्थत्वाभावात् तत्र लकारविधिः स्यादिति चेत् तर्हि कृतामपि कर्तृकर्मादिवाचित्वं न सिद्ध्येत्. दर्शनान्तरीयं रीत्या इत्युक्ते दर्शनान्तरम् अत्र मीमांसा. मीमांसारीत्या व्यापारस्य धात्वर्थत्वं नास्ति. अर्थात् मण्डनमिश्रमते सर्वेषामपि व्यापाराणां प्रत्यार्थत्वं धात्वर्थत्वं नास्ति. खण्डदेवमते कृतेः अर्थात् यत्नस्य धात्वर्थत्वं नास्ति, प्रत्यार्थत्वमेव. अतः लकारविधिः व्यापारार्थे इति ते वदन्ति. यदि एवं ते वदन्ति तर्हि कृतामपि कर्तृकर्मादिवाचित्वं न सिद्ध्येत्. एवमेव उच्यते भूषणसारे. अथ दर्शनान्तरीयरीत्या व्यापारस्य धात्वर्थत्वाभावात् तत्र लकारविधिः स्यादिति चेत् तर्हि कृतामपि कर्तृकर्मादिवाचित्वं न सिद्ध्येत्. कर्तरि कृत् लः कर्मणि च भावे च कर्मकेभ्यः इति तत्र कर्तरि एव कृत्प्रत्ययानां सामान्यतः प्रतिपादनं. पुनः अपवादरूपेण केषाञ्चित् प्रत्ययानां कर्मार्थत्वं केषाञ्चित् करणार्थत्वम् इत्यादि कृत्प्रत्ययानां. तत्र कर्तरि कृत इत्यत्र यदि ते धर्मः अर्थः कर्तृनिष्ठधर्मः अर्थात् कर्तृत्वम् अर्थः, पुनः कर्मनिष्ठधर्मः एवञ्च कर्मत्वम् अर्थः इति स्वीकुर्वन्ति ते. तर्हि को दोषः इत्युक्ते कृत् प्रत्ययानां कर्ता कर्म इत्यादि अर्थाः, न तु कर्तृत्वं कर्मत्वमिति. यतः पाणिनिः कर्तरि कर्मणि इत्येव विधत्ते. यदि मीमांसकानां मतं स्वीकृत्य धर्मिणं परित्यज्य अर्थात् कर्तारं कर्म च परित्यज्य तत्र विद्यमानस्य धर्मस्य कर्तृत्वस्य कर्मत्वस्य च लकारार्थत्वं स्वीक्रियते तर्हि दोषः अस्ति. यतः कर्तरि कृत् इति सूत्रादेव कर्तरि इति अनुगृह्यते लः कर्मणि च भावे च अकर्मकेभ्यः सूत्रे. एवञ्च तत्र कर्मत्वम् अर्थः नास्ति, कर्तृत्वमपि अर्थः नास्ति इति वैयाकरणानां मतं. यदि मीमांसारीत्या तत्र अर्थः स्वीक्रियते तर्हि एवं दोषः भवति. यतः उभयस्मिन्नपि कर्तरि कृत् इति सूत्रे तथा लः कर्मणि च भावे च कर्मकेभ्यः सूत्रे च कर्तरि कर्मणि इति अस्ति. तस्य योगः तद्वत् क्षेमम् उभयं तुल्यं भवति. उभयोरपि तद् योगः तुल्यः क्षेमं तुल्यम्. अर्थात् योगः नाम अलब्धलाभः योगः. अर्थात् तिङ्प्रत्ययस्य लकारादेशस्य तिङ्प्रत्ययस्य अर्थः कर्ता कर्म इति अस्ति. तर्हि कर्ता कर्म इति अर्थः तत्र कर्तरि कृत इत्यत्र लभ्ये तर्हि स एव अर्थः लः कर्मणि च भावे च अकर्मेभ्यः इत्यपि इत्यत्रापि लभ्यते. एवञ्च योगः
उभयोः योगः अर्थलाभः समानः। यदि तत्र कर्तरि कृत इत्यत्र लब्धस्य लक्षणं क्षेमं, यदि लब्धस्य अर्थस्य लक्षणं तत्र भवति कर्तरि कृत इत्यत्र कर्तरि इत्यस्य कर्तरि इत्येव अर्थः न तु कर्तृत्वम् इत्यर्थः। तर्हि कर्ता इत्येव अर्थः कर्तरि कर्तृशब्दस्य। तर्हि तद्वदेव अत्रापि यः कर्मणि च भावे च कर्मभ्य इत्यत्रापि कर्तृशब्दः गृहीतः अस्ति, तस्यापि अर्थः तथैव संरक्षणीयं स्यात्, एवञ्च क्षेममपि तुल्यं स्यात्। एवञ्च द्विधा व्याख्यानम् उचितं नास्ति। एकत्र कर्तरि इत्यस्य अर्थत्वेन कर्ता एव अर्थः स्वीक्रियते, अपरस्मिन् सूत्रे स एव कर्तृशब्दः अस्ति, तस्य कर्तृत्वमित्यर्थः स्वीक्रियते। कर्तृत्वं नाम कृतिः इति अर्थः मीमांसकैः स्वीक्रियते, अतः भावना इति अर्थः स्वीक्रियते। तर्हि उचितं नास्ति, यतः द्वयोः योगक्षेमं तुल्यमेव भवति। पुनः मीमांसकानां केषाञ्चित् मतं पुनरपि उच्यते। अपि च मीमांसकानां कृतामिव आख्यातानामपि कर्तृवाचित्वमस्तु। भावनाया एव आक्षेपेण कृतादिवत् प्रतीतिसम्भवे वाच्यत्वं मास्तु। एवञ्च खण्डदेवस्य मीमांसकस्य मतानुसारेण उच्यते कृतामिव आख्यातानामपि कर्तृवाच्यत्वम् अस्तु इति वयं वदामः, वैयाकरणाः वदामः। कृतामिव आख्यातानामपि कर्तृवाचित्वम् अस्तु। भावनायाः एव आक्षेपेण कृतादिवत् प्रतीतिसम्भवः। यथा भावनायाः आक्षेपः कर्तुं शक्यते, तदानीं कर्ता अस्ति इति कारणेन कृतां अर्थः कर्ता कर्म इत्याद्यर्थाः। तत्र यत्र कृत् प्रत्ययस्य कर्ता अर्थः अस्ति, तत्र भावनायाः प्रतीतिः कथं भवति इति प्रश्ने सति मीमांसकाः वदिष्यन्ति तत्र कर्ता अस्ति इत्यनेन तत्र कर्ता कथम् अर्थः भवति इति चेत् कर्ता तत्र उकारः अस्ति प्रत्ययेन। एवञ्च भावना अस्ति वा, तदानीं भावनायाः आक्षेपः भवति। आक्षेपः नाम येन विना यद् अनुवन्नं तेन तत् कल्पनम् आक्षेपः। भावनां विना कर्ता अनुवन्नः। कृत्प्रत्ययस्य अर्थः कर्ता उक्तः, परन्तु तत्र पक्ता इत्यादि कृदन्तप्रयोगे मीमांसकमते भावना नास्ति अर्थः। पजधातोः फलमेव अर्थः। तृच् प्रत्ययस्य कर्ता अर्थः। एवं तर्हि तत्र व्यापारः, तेषां मते भावना एव व्यापारः। भावना कथम् अर्थः लिप्यते इति चेत् ते वदिष्यन्ति आक्षेपात्। अर्थात् कर्ता अस्ति इत्यतः व्यापारस्य आश्रयः एव कर्ता। अत्र शब्देन कर्ता अर्थः न लभ्यते, अतः भावना अस्ति इति कारणेन अत्र भावनार्थः न लिप्यते, अत्र कर्ता अस्ति इति कारणेन भावना आक्षिप्यते। भावनां विना कर्ता अनुपन्नः इत्यनेन अत्र कर्ता अस्ति इत्यतः भावना अपि अस्ति इति ज्ञायते, ते वदन्ति। एवं तर्हि वयम् एवं वदामः, वैयाकरणाः एवं वदामः, आख्यातानामपि इदानीम् अस्माभिः यथा उच्यते तथैव कर्तृवाचित्वं
कर्तृवाचित्वम् अस्तु। एवं तर्हि भावना कथं प्रतीयते? मीमांसकानां मते तिङ्प्रत्ययस्य अर्थः भावना। भावना कथं प्रतीयते? कृत्प्रत्ययस्थले यथा भावना आक्षेपेण लिप्यते तथा अत्रापि यदि आख्यातस्य तिङ्प्रत्ययस्य कर्ता अर्थः तर्हि भावना आक्षेप्तुं शक्यते। भावना आक्षेपलभ्या। तदानीं खण्डदेवादीनां मते तथा सति प्राधान्यं तस्याः न स्यात्। यदि आक्षेपलभ्या भावना तर्हि भावनायाः प्राधान्यं न स्यात्। यतः मीमांसकानां मते भावना प्रधानं भवति। भावनामुख्यविशेषकशाब्दबोधः मीमांसकानां मते। एवञ्च यजेतस्वर्गकामः इत्यादि प्रयोगेषु तत्र लकारार्थभूतस्य लकारस्य आदेशभूतस्य त इत्यस्य अर्थरूपेण या भावना आगच्छति सा भावना एव प्रधानं भवति इति ते वदन्ति। यदि आक्षेपेण भावना तत्र लभ्यते इति वयं वदामः तर्हि तत्र भावनायाः प्राधान्यं न स्यात् इति मीमांसकानां पूर्वोक्षः। तत्र तथा सति प्राधान्यं तस्य न स्यादिति इति पूर्वोक्षस्य खण्डनं चेत् न इति। कथम् इति चेत् घटमानीयेत्यादौ आक्षिप्तव्यक्तेरपि प्राधान्यवत् उपपत्तेः। घटमानय इति प्रयोगः। मीमांसकानां मते शब्दस्य जातौ शक्तिः एवञ्च घटः इत्यस्य घटव्यक्तिः अर्थः नास्ति, घटत्वजातिः अर्थः अस्ति। एवं घटमानय इत्युक्ते घटजातेः आनयनं न शक्यं। पुनः कथं व्यक्तेः आगमनं सम्भवति इति चेत् घटशब्दे विद्यमान अर्थरूपेण विद्यमान जात्या घटव्यक्तेः आक्षेपः। एवञ्च जात्याक्षिप्तव्यक्तेः आनयनं भवति घटमानय इत्यत्र। तत्र आक्षिप्तव्यक्तेः प्राधान्यमस्ति। यथा तत्र जात्य आक्षिप्तस्य व्यक्तेः प्राधान्यं तद्वत् अत्र तिङन्तस्थले तिङ्प्रत्ययस्य अर्थः कर्ता इति स्वीक्रियते। भावना आक्षेपलभ्या इति अङ्गीक्रियते तर्ह्यपि भावनायाः प्राधान्यस्य न्यूनता न स्यात् इति अस्माकं प्रत्युत्तरम्। पचतीत्यादौ पाकं करोतीति भावनायाः विवरणदर्शनात् वाच्यत्वम् इति चेत् पाकानुकूलव्यापारवतः कर्तुरपि विवरणविषयत्वाविशेषात्। तत्र मीमांसकाः वदिष्यन्ति पचति इत्यस्य व्याख्यानं पाकं करोति। करोति इति कृधातुना भावना उच्यते। एवञ्च भावनायाः विवरणं पाकं करोति इत्यत्र करोति इत्यंशेन कृधातुना उच्यते। एवञ्च विवरणदर्शनात् पाकं करोति इत्यत्र भावनायाः विवरणम् अस्ति इत्यनेन तत्र विवरणं दृश्यते इत्यनेन भावनायाः वाच्यत्वं पचति इति तिङन्तस्थले एवञ्च तिङ्वाच्यत्वं भावनायाः अस्ति इति मीमांसकाः वदन्ति। तर्हि पाकानुकूलव्यापारवतः कर्तुरपि विवरणविषयत्वाविशेषात्। तत्र पाकानुकूलव्यापारवान् कर्ता अस्ति एवञ्च कर्तुः अपि विवरणविषयत्वमस्ति।
പാകം കരോതി ഇത്യത്ര ന കേവലം പാകശബ്ദേന ഫലം തദനന്തരം കരോതി ഇത്യനേന ഭാവന അപിതു തത്ര കർത്ത അപി അർത്ഥഃ ഭവതി വിവരണം കർത്തുഃ അപി വിവരണമസ്തി ഇത്യതഃ ഭാവനായാः യഥാ തഥാ കർത്തുഃ അപി തത്ര അർത്ഥത്വേന പ്രാപ്തിः अस्ति इति स्वीकर्तव्यम् एवञ्च विवरणम् उभयोः तुल्यं व्यापारस्य अर्थात् भावनायाः यथा विवरणं भवति तथैव कर्तुः अपि विवरणम् अत्र पाकं करोति इत्यत्र अस्ति तदानीं मीमांसकाः कदाचित् वदिष्यन्ति कर्तुः विवरणं तात्पर्यार्थविवरणं पाकं करोति इति अशब्दार्थकर्मत्वविवरणवत् इतरेतरयोगद्वन्द्वे समुच्चयांशविवरणवद् वा न तदर्थनिर्णायकम् एवं मीमांसकानां कथनमस्ति कर्तृविवरणं तात्पर्यार्थविवरणं तत्र शब्दस्य अर्थः नास्ति पचति इति तिङन्तपदस्य अर्थव्याख्याने कर्तुः अपि बोधः अस्माकं भवति परन्तु तत्र कर्तुः विवरणं शब्दार्थविवरणं नास्ति तात्पर्यार्थविवरणमस्ति तत्र कथं तत्र दृष्टान्तं वदति पाकं करोति इत्यत्र कर्म अपि अर्थः पाकम् अम् इति प्रत्ययेन कर्मत्वविवरणमस्ति वस्तुतः पचति इत्यत्र धातुना कर्म न प्रतिपाद्य अत्र पुनः पाकं करोति इति तत्र द्वितीयान्तेन कथं कर्मत्वं विव्रियते तदानीं वयं वदामः तात्पर्यार्थविवरणं तत्र तात्पर्यार्थविवरणं यथा भवति तथैव कर्तुः अपि विवरणं भवति इति मीमांसकाः पुनः ते वदन्ति इतरेतरयोगद्वन्द्वे समुच्चयांशविवरणम् अस्ति इतरेतरयोगद्वन्द्वः रामश्च कृष्णश्च रामकृष्णौ तत्र चकारेण समुच्चयः विव्रियते समुच्चयस्य विवरणं भवति चकारस्य विवरणमेव समुच्चयः तत्र रामकृष्णौ इत्यत्र वस्तुतः समुच्चयबोधकं पदं किमपि नास्ति रामकृष्णौ इति समासे द्वन्द्वसमासे परन्तु विवरणे समुच्चयः अस्ति चकारेण रामश्च कृष्णश्च रामकृष्णौ तत्र अशब्दार्थस्य समुच्चयस्य यथा विवरणं तद्वदेव तत्र पचति इत्यत्र कर्तुः अपि विवरणं पचति इत्यत्र पाकं करोति इत्यत्र यथा कर्मणः अशाब्दार्थस्य विवरणम् इतरेतरयोगद्वन्द्वे रामकृष्णौ इत्यत्र यथा रामश्चासौ कृष्णश्च इति विवरणम् एवञ्च समुच्चयस्य अशब्दार्थस्य विवरणं तथैव पचति इत्यत्र कर्तुः विवरणम् इति मीमांसकमतम् एवं न वक्तव्यम् इति वयं वदामः न च कर्तुर्विवरणं तात्पर्यार्थविवरणं पाकं करोति इति अशब्दार्थकर्मत्वविवरणवत् इतरेतरयोगद्वन्द्वे समुच्चयांशविवरणवद्वा न तद् अर्थनिर्णायकम् इति वाच्यमिति न च इत्यारभ्य वाच्यम् इति अस्माभिः तद् न वक्तव्यमिति उच्यते कस्मात् भावनायामपि तुल्यत्वात् भावनाविषयेपि वयं कथयितुं शक्नुमः यथा तत्र अशब्दार्थस्य समुच्चयस्य विवरणं यथा वा
अशब्दार्थस्य कर्मत्वस्य विवरणं तद्वदेव भावनायाः अपि विवरणमिति वक्तुं शक्यते अस्माभिः। अतः तत्र कर्तृत्वं कर्ता एव अर्थः अस्तु, कर्ता एव तिङ्प्रत्ययस्य अर्थः अस्तु, भावना आक्षेपेण लिप्यते इति मीमांसकैः कस्मात् न स्वीक्रियते इति अस्माकं तत्र प्रश्नः। पुनः मूले उच्यते किञ्च पचति देवदत्त इत्यत्र अभेदान्वय दर्शनात् तदनुरोधेन कर्तुर्वाच्यत्वम् आवश्यकं पक्ता देवदत्त इतिवत्। पचति देवदत्तः इत्यत्र अभेदान्वयः दृश्यते। पचति देवदत्तः, पचति इत्यस्य पाककर्ता एवञ्च पाककर्ता देवदत्तः इति प्रतीतिः अस्ति। एवञ्च तदनुरोधेन कर्तुर्वाच्यत्वम् आवश्यकं। कर्ता तत्र प्रत्ययस्य तिङ्प्रत्ययस्य कर्ता, तिङ्प्रत्ययस्य अर्थः कर्ता तत्र आवश्यकः। कस्मात् देवदत्तः इति पदेन सामानाधिकरण्यार्थम्, एवमेव सामानाधिकरण्यमेव अस्माकं बोधे अस्ति। देवदत्ताभिन्नकर्तृकः पाकव्यापारः इति वैयाकरणानां मतं। पुनः मीमांसकानां तर्हि देवदत्तकर्तृक पाकभावना एवञ्च देवदत्तस्य अपि सामानाधिकरण्यम् एवं कर्त्रा एवञ्च अतः कृदन्तस्थले कर्तुर्वाच्यत्वं प्रत्यार्थेन अर्थत्वेन कर्ता वाच्यः। यथा पक्ता देवदत्तः इत्यत्र पक्ता देवदत्तस्य पाचकः देवदत्तः, तद्वत् पचति देवदत्तः इत्यत्रापि पाककर्ता एव देवदत्तः भवितुमर्हति। एवञ्च देवदत्ताभिन्नकर्तृका पाकभावना इत्यर्थः स्वीकर्तव्यः। तदानीं मीमांसकाः वदिष्यन्ति, मीमांसकाः तत्र कृत्प्रत्ययानां कर्ता इति अर्थं स्वीकुर्वन्ति, परन्तु तिङन्तस्थले तिङ्प्रत्ययस्य कर्ता इति अर्थं न स्वीकुर्वन्ति। अतः यदि पचति देवदत्तः इति सामानाधिकरण्यं दृश्यते, अत एव अभेदान्वयः इति वयं वदामः, तर्हि ते वदिष्यन्ति अभेदबोधे समानविभक्तिकत्वं नियामकं तच्च अत्र नास्ति। अभेदबोधे समानविभक्तिकत्वं नियामकम्। इदानीम् अभेदः तत्र संसर्गे अभेदः अस्ति, तर्हि तत्र समानविभक्तिकयोः पदयोः अभेदबोधः, तदर्थयोः समानविभक्तिकयोः पदयोः अर्थयोः अभेदः भवति इति वदामः। तर्हि अत्र पचति देवदत्तः इत्यत्र समानविभक्तिकत्वं नास्ति, अतः अभेदबोधः न उचितः। एवञ्च मीमांसकाः कथयितुम् उत्सहन्ति, न च अभेदबोधे समानविभक्तिकत्वं नियामकं तच्चात्र नास्ति इति वाच्यमिति अस्माकं प्रत्युत्तरं, तान् प्रति अस्माकं कथनं। किं कारणं? मीमांसकानामपि सोमेन यजेत स्तोकं पचति
राजपुरुषः इत्यादौ अभेदबोधः अस्ति। ते अङ्गीकुर्वन्ति सोमेन यजेत। किं सोमेन इत्यत्र यजिधातोः अर्थः फलभूतः अर्थः यागः अस्ति। एवञ्च सोमेन इत्यस्य सोमपदे लक्षणा स्वीकृत्य मत्वर्थे लक्षणा स्वीकृत्य सोमवता यागेन स्वर्गं भावयेत् इति ते अर्थं स्वीकुर्वन्ति। एवञ्च सोमेन इत्यत्र सोमपदे लक्षणा स्वीकृत्य तस्य अर्थस्य यज् धात्वर्थ यागेन फलभूतेन यागेन अभेदान्वयं स्वीकुर्वन्ति मीमांसकाः। तत्र समानविभक्तिकत्वं नास्ति। समानविभक्तिकत्व अभावेपि ते तत्र अभेदान्वयं स्वीकुर्वन्ति। तद्वत् मीमांसकानां मतं वयमपि स्वीकुर्मः। अतः यागादिविषये तेषामेव वचनं प्रमाणं भवति। वयम् अपि स्वीकुर्मः। वयमपि तत्र लक्षणां स्वीकृत्य सोमवता यागेन इति अर्थं स्वीकुर्मः। स्तोकं पचति इति प्रयोगः अस्ति। सर्वैरपि अङ्गीक्रियते। स्तोकं पचति। स्तोकं पचति इति स्तोकमिति क्रियाविशेषणं क्रियाविशेषणानां कर्मत्वं क्लीबता च इति वयं वदामः। अत एव स्तोकमिति द्वितीयः अस्ति। कुत्र अन्वयः? स्तोकपदार्थस्य कुत्र अन्वयः? स्तोकपदार्थः अल्पः। एवञ्च स्तोकं पचति इत्यस्य पचधातोः अर्थभूतफलम् अल्पमेव भवति। तादृश पाकक्रिया अस्ति इत्येव तत्र अर्थः। एवञ्च स्तोकशब्दस्य पचधात्वर्थ फले अन्वयः। सर्वेषाम् एवं भवति। मीमांसकानामपि एवं भवति। स्तोकं पचति इत्यत्र तत्रापि समानविभक्तिकत्वं नास्ति। एवञ्च समानविभक्तिकत्वेन अभेदान्वयः इति नैव वक्तुं शक्यते। यतः स्तोकशब्दस्य अर्थः पचधातोः अर्थे फले अभेदेन संसर्गेण अन्वेति। पुनः राजपुरुषः इत्यत्र राज्ञः पुरुषः राजपुरुषः। समासे राज इत्येव पूर्वपदम्। एवञ्च राजशब्दे राजसम्बन्धि इति लक्षणां स्वीकृत्य राजसम्बन्ध्यभिन्नः पुरुषः इत्यर्थः स्वीक्रियते। तत्रापि अभेदबोधः अस्ति। तत्रापि समानविभक्तिकत्वं नास्ति। अभेदबोधः स्वीक्रियते च। अतः यदि तत्र समानविभक्तिकत्वं नास्ति, कुत्र पचति देवदत्तः इत्यत्र समानविभक्तिकत्वं नास्ति, अतः अभेदबोधः अपि न भवेत् इति मीमांसकानां मतं। तर्हि तैः अङ्गीकृतेषु सोमेन यजेत, स्तोकं पचति, राजपुरुषः इत्यादि प्रयोगेषु अपि अभेदबोधानापत्तिः अभेदबोधस्य अनापत्तिः तत्र भविष्यति। न च लक्षणया कर्तुरुक्तत्वात् सामानाधिकरण्यं पिङ्गाक्ष्यादि यौगिकानामपि दिव्यवाचित्व अनापत्तेः। तत्र यदि मीमांसकाः वदिष्यन्ति तत्र लक्षणया कर्तुरुक्तत्वात् सामानाधिकरण्यं लक्षणावृत्तिं स्वीकृत्य यदि कर्तार्थः नास्ति, भावना एव अर्थः, देवदत्तः पचति इत्यत्र तद्वदेव सोमेन यजेत इत्यत्र स्तोकं पचति इत्यत्र राजपुरुष इत्यत्र सर्वत्र लक्षणया कर्तुः उक्तत्वात् सामानाधिकरण्यम् इति सामानाधिकरण्यं स्वीकृत्य अभेदान्वयः स्वीकृत्य तर्हि अन्यत्र मीमांसकैः
यत्र वाचकत्वं यौगिकशब्दानां वाचकत्वं स्वीक्रियते तत्र कथम् इति प्रश्नः। न च लक्षणया कर्तृयुक्तत्वात् सामानाधिकरण्यं पिङ्गाक्ष्यादि यौगिकानामपि द्रव्यवादित्व अनापत्तेः। मीमांसकानां यागद्रव्यप्रतिपादनावसरे वाक्यमस्ति पिङ्गाक्ष्या एकहायिन्या सोमं क्रीणाति। पिङ्गाक्ष्या एकहायिन्या एवञ्च तत्र द्रव्यं न उक्तं। पिङ्गाक्षी इति यौगिकः शब्दः। योगः अवयवयोगः प्रकृतिप्रत्यययोगो वा तेन निष्पन्नः शब्दः अस्ति यौगिकः शब्दः। तस्य शब्दस्य अर्थः यौगिकशब्दस्य अर्थः अस्ति। तत्र यौगिकशब्दस्य वाच्यः अर्थः वा लक्ष्यः अर्थः वा। एवञ्च पिङ्गाक्षी पिङ्गे अक्षिणी यस्याः सा पिङ्गाक्षी। पिङ्गाक्ष्या एकहायन्या एकः हायनः वयः यस्याः सा एकहायिनी तया। एवञ्च सोमस्य क्रयणार्थं यद् प्रदीयते मूल्यरूपेण तद्द्रव्यं किम्? अत्र पिङ्गाक्षी इत्युक्तं। पिङ्गाक्ष्या सोमं क्रीणाति। अरुणया पिङ्गाक्ष्या सोमं क्रीणाति। अरुणया पिङ्गाक्ष्या एकहायन्या। परन्तु द्रव्यं किमिति तत्र न उक्तं। परन्तु मीमांसकाः वदन्ति तत्रापि द्रव्यम् उक्तमस्ति। न तु केवलं पिङ्गस्य ग्रहणम् अक्ष्णः ग्रहणं, न तु एकहायनशब्दे हायनशब्दस्य अर्थग्रहणम् एकस्यापि अर्थग्रहणम् एवं न अवयवार्थग्रहणमेव न अधिकतया यौगिकशब्दस्य अर्थे द्रव्यमपि वाच्यं भवति। तद्द्रव्यं किं? तद्द्रव्यं स्त्रीत्वविशिष्टा अस्ति। स्त्रीत्वविशिष्टं द्रव्यं। स्त्रीत्वविशिष्टं द्रव्यं किमिति चेत् तत्र मीमांसकाः वदन्ति तत्र प्रकरणे अस्ति गवाते क्रीणानि। गवाते क्रीणानि इत्यत्र गवा इत्युक्तमस्ति। एवञ्च गौः अस्ति प्रकरणे। परन्तु मीमांसकाः अत्रैव तत्र द्रव्यं गौः भवति। अत्रैव द्रव्यस्य वाच्यत्वमस्ति इति मीमांसकानां मतं। कुत्र? पिङ्गाक्षी इति यौगिके। तत्र यदि वाच्यत्वं स्वीक्रियते तर्हि अत्रापि वाच्यत्वं स्वीकर्तुं शक्यते। यदि अन्यथा लक्षणया एव लक्षणा पिङ्गाक्षी इत्यत्र अस्माकं तु समासविधानमस्ति इति वैयाकरणानां तत्र पिङ्गे अक्षिणी यस्याः सा इति वाच्यत्वमस्ति। परन्तु मीमांसकाः कथं तत्र समाधानं वदिष्यन्ति? एवं तत्र तेषां लक्षणा स्वीकारे दोषो नास्ति। परन्तु ते तत्र वाचकत्वमेव द्रव्यवाचकत्वमेव वैश्वदेवी इत्यादिषु स्वीकुर्वन्ति। वैश्वदेवी पिङ्गाक्षी वैश्वदेवी इति तत्सिद्धान्तं। विश्वे देवता विश्वे देवा देवता विश्वे देवा देवता यस्याः सा वैश्वदेवी तप्ते पयसि दध्यानीयति सा वैश्वदेवी आमिक्षा। वैश्वदेवी आमिक्षा इत्युच्यते। एवञ्च वैश्वदेवी इत्यस्य कः अर्थः? विश्वे देवाः देवता इत्येव अवयवार्थः। पुनः तत्र विश्वे देवा देवताः
देवता विश्वे देवा देवता यस्याः इति तत्सिद्धान्तस्थले वैश्वदेवी इति तत्सिद्धान्तस्थले द्रव्यवाजित्वं ते वदन्ति मीमांसकाः तत्रापि लक्षणया साधयितुं शक्यते इति वयं वदामः यदि अतः तादृशकथनं नोचितमिति एवम् एव वयं वदामः। पुनः अक्षिणी यस्य विश्वे देवा देवता अस्येति विग्रहदर्शनात् प्रधानषष्ट्यर्थ एव अनुशासनलाभात्। तत्र अस्माकं वैयाकरणानां मते प्रधानषष्ट्यर्थे यस्याः इति विश्वे देवा देवता अस्य इत्यादि तत्र दर्शनात् विग्रहदर्शनात् प्रधानषष्ट्यर्थे अस्माकं व्याकरणशास्त्रेण अनुगृहीतः प्रयोगः व्याकरणशास्त्रेण एवञ्च अस्माकं दोषो नास्ति तत्रैव अस्माकम् अनुशासनमस्ति दोषो नास्ति। तथा च अरुणया पिङ्गाक्षैकघायिन्या सोमं गृह्णातीति वाक्ये द्रव्य अनुक्तेः आरुण्यस्य स्ववाक्योपात्तद्रव्ये एव अन्ये प्रतिपादक अरुणाधिकरणोच्छेदापत्तिः। अरुणाधिकरणमित्यस्ति अरुणाधिकरणे तत्र प्रतिपादनमस्ति स्ववाक्योपात्तद्रव्ये एव आरुण्यस्य अन्वयः अरुणया पिङ्गाक्ष्या एवञ्च तत्रैव वाक्ये द्रव्यम् अस्माकं समासेन स्वीकर्तुं शक्यते परन्तु मीमांसकाः तत्र अपि द्रव्यं स्वीकुर्वन्ति परन्तु अन्यत्र लक्षणया यथा स्वीक्रियते तथा अत्रापि स्वीक्रियं शक्यते। यदि तत्र वाच्यत्वं न स्वीक्रियते तर्हि तादृशस्य द्रव्यप्रतिपादकविवरणस्यापि उच्छेदः स्यात्। पुनः द्रव्यवाचकत्वसाधकमूलयुक्तेः सामानाधिकरण्यस्य उक्तरीत्या उपपत्तेरिति प्रपञ्चितं विस्तरेण बृहद्वैयाकरणभूषणे। द्रव्यवाचकत्वसाधकानि तत्र मूलयुक्तिवचनानि सन्ति एवञ्च सामानाधिकरण्यं प्रतिपाद्यते तत्र एवञ्च सामानाधिकरण्यम् अत्रापि पचति देवदत्तः इत्यत्रापि सामानाधिकरण्यं साधयितुं शक्यते। एतत् सर्वं कौण्डभट्टेन विरचिते बृहद्वैयाकरणभूषणे विस्तरेण प्रतिपादितम्। तिङ् इति बोधकरूपा शक्तिः तिङ्ष्वेव इत्यभिप्रायेण इदं फलव्यापारयोर्थात् राश्रयेतु तिङः स्मृताः। तत्र तिङः इत्युक्तम् एवञ्च लकाराः इति नोक्तं परन्तु तिङः इत्युक्तं। कस्मात् लकाराः पाणिनिना शास्त्रे कृत्रिमरूपेण स्थानिरूपेण कल्पिताः तेषाम् आदेशरूपेण प्रयोगे विद्यमानाः ति इत्यादयः प्रत्ययाः प्रतिपादिताः। आदेशाः यद्यपि ते भवन्ति तथापि बोधकतारूपा शक्तिः कर्त्राद्यर्थप्रतिपादकत्वशक्तिः प्रयोगसमवायिनां ति इत्यादीनाम् एव। एवञ्च बोधकतारूपा शक्तिः तिङ्ष्वेव इत्यभिप्रायेण तिङः स्मृताः आश्रयेतु तिङः स्मृताः इति उक्तम्। एवम् इदानीं पचति इत्यादि स्थलेषु धातोरर्थः व्यापारः
फलञ्च इत्युक्तं। तदनन्तरं तिङर्थः कर्तृकर्मणि इत्यप्युक्तं। पुनः कथमस्ति एकस्मिन् वाक्ये तद्वत् तत्र धातोः अर्थः फलं व्यापारश्च तर्हि तयोः परस्परं सम्बन्धः कीदृशः भवति इत्यादि सर्वं विवरणीयमस्ति। अतः पदार्थं निरूप्य वाक्यार्थं निरूपयति। फले प्रधानं व्यापारः तिङर्थस्तु विशेषणम् इति। तत्र फलं किं? फलं विक्लित्यादिफलं। विक्लित्तिः फलमस्ति पचधातोः। अन्येषामपि धातोः फलविशेषाः सन्ति। तत्र अवगमने क्लेशः नास्ति फलस्य। तत्र पचधातोः विक्लित्तिः अवयवशैथिल्यं भवति। तण्डुलस्य ओदननिर्माणार्थं पाककरणे सति तण्डुलस्य तापजलसंयोगेन परिवर्तनं भवति। एवञ्च तत्र तण्डुलस्य परिवर्तनेन ओदनः निष्पाद्यते। एवं तत्र यत् सम्भवति यदस्ति एवञ्च परिणामेन प्राप्तं तस्य नाम विक्लित्तिः इति स्वीक्रियते। तद् फलं तत्र कदाचित् इदानीन्तनकाले वयं वदामः पचति इत्यर्थ उक्ते सति, पचति इति पदे श्रुते सति ओदनं पचति कश्चित्। यदि फलमिति वयं वदामः तर्हि ओचनं पचति कश्चित् अन्येषां कृते विक्रयणाय, तर्हि ततः लाभः भवति, धनलाभः भवति इति। तादृशलाभोऽपि तत्त्वतः भवति वा न वा इति चेत् न। पाकव्यापारेण यद्फलं निष्पाद्ये तदेव, तदनन्तरं तत्फलेन यः लाभः अस्ति सः लाभः धात्वर्थः फलं नास्ति। न लाभादिप्रयोजनम् इति वाक्यपदीये उक्तमस्ति। यस्यार्थस्य प्रसिद्ध्यर्थम् आरभ्यन्ते पचादेः स प्रधानं फलं तेषां न लाभादिप्रयोजनम् इति। एवञ्च विक्लित्यादिफलमस्ति। विक्लित्यादिफलं प्रति फले प्रधानं व्यापारः। फलापेक्षया अथवा फलनिरूपितं प्रधानं व्यापारः। पुनः तिङर्थस्तु विशेषणं भवति। तिङर्थः विशेषणं भवति। कस्य विशेषणमिति पूर्वमुक्तम् आश्रयेषु तिङः स्मृताः इति। एवञ्च फलाश्रयः कर्म, व्यापाराश्रयः कर्ता। तिङर्थः कर्ता व्यापारस्य विशेषणं। तिङर्थः कर्म फलस्य विशेषणम्। एवञ्च तिङर्थाः इति वयं वदामः। एवञ्च तिङर्थाः के? कर्तृकर्मसङ्ख्याकालाः। न केवलं कर्तृकर्मणि तिङर्थौ अपि तु कर्तृकर्मसङ्ख्याकालाः तिङर्थाः। तत्र कर्तृकर्मणि फलव्यापारयोर्विशेषणे कर्ता व्यापारस्य विशेषणं, कर्म फलस्य विशेषणं। पुनः संख्या अस्ति। संख्या कस्य विशेषणं भवति? संख्या कर्तृप्रत्यये कर्तरि विशेषणत्वेन अन्वयति। कर्मप्रत्यये कर्मणि समानप्रत्ययोपात्तत्वात्
पचति इति वयं वदामः तिप्रत्ययस्य अर्थः कर्ता अस्ति। कर्म नास्ति, कर्ता अस्ति इति बोधनाय अस्माकं प्रमाणम् अस्ति, वयं पठिष्यामः। तत्र पचति इत्यत्र विकरणप्रत्ययः शप् अस्ति इति कारणेन वयं जानीमः तत्र प्रत्ययस्य अर्थः कर्ता अस्ति। ति इत्यत्र एकत्वसंख्या अपि अस्ति, तद्वत् कालः अपि अस्ति। पचति इत्यत्र ति इति प्रत्ययस्य कर्ता अर्थः अस्ति, संख्या एकत्वसंख्या अस्ति, पुनः कालः वर्तमानकालः अपि अर्थः अस्ति। एवञ्च कुत्र अन्वयति इति चेत् कर्ता, कालः, संख्या एतत् सर्वं समानेन एकेन तिप्रत्ययेन उच्यते इत्यतः तत्र प्रत्ययस्य अर्थभूतस्य संख्याविशेषस्य तथा प्रत्ययस्य अर्थभूतस्य कालविशेषस्य च कुत्र अन्वयः। एवञ्च संख्याकर्तृप्रत्यये कर्तरि, पुनः कर्मप्रत्यये कर्मणि, परन्तु कालस्य तत्र अन्वयः कर्तुं न शक्यते, पश्चात् प्रतिपाद्यते सम्यक्। एवं कर्तरि संख्यायाः, कर्ता येन प्रत्ययेन उक्तः तेन प्रत्ययेनैव संख्या अपि उच्यते, अतः संख्यायाः कर्तरि अन्वयः। कालः अपि समानेन प्रत्ययेन उच्यते, परन्तु प्रमाणान्तरैः ज्ञायते, अन्यथा अस्माभिः ज्ञायते कालस्य अन्वयः कर्तरि वा कर्मणि वा नास्ति। पच्यते इति कर्मप्रत्ययसमव्याहारे सति ते इत्यनेन कर्म उच्यते, तद्वत् संख्या अपि उच्यते। अतः संख्यायाः कुत्र अन्वयः? कर्मणि अन्वयः। एवञ्च एकत्वविशिष्टं कर्म तत्र। पचति इत्यत्र एकत्वविशिष्टः कर्ता। एवञ्च संख्यायाः कर्तृप्रत्ययसमव्याहारे सति, कर्तृप्रत्ययसमव्याहारः नाम कर्तृ अर्थे, कर्ता इत्यर्थे यः प्रत्ययः तस्य धातुना समाहारे सति कर्तृप्रत्ययस्य अर्थभूतस्य संख्याविशेषस्य कर्तरि अन्वयः। कर्ता तु धात्वर्थव्यापारे विशेषणम्। एवञ्च पचति इत्यस्य कः अर्थः? पचति इत्यस्य संख्यां कर्तारं च योजयित्वा व्यापारे अन्वयं कृत्वा वयं वदामः एककर्तृकव्यापारः, एककर्तृकविक्लित्यनुकूलः व्यापारः पचति इत्यस्य अर्थः। फलमित्यत्र फलं तर्हि कर्मणि प्रयोगे धात्वर्थः फलमस्ति। एवं तर्हि तत्र फले अन्वयः तर्हि एककर्म, एककर्मकमस्ति। एवञ्च फलाश्रयः, एककर्माश्रयः फलं, पुनः तत्र व्यापारः अपि अस्ति। व्यापारस्य विशेषणं फलं भवति इत्यत्र एक आश्रय फल
जनकः व्यापारः, व्यापारः फलस्य जनकः निष्पादकः, एवमेव अर्थः तत्रापि सम्भवति। तथा च आख्यातार्थसंख्याप्रकारकबोधं प्रति आख्यातजन्यकर्तृकर्मोपस्थितिः हेतुः इति कार्यकारणभावः फलितः। आख्यातार्थसंख्याप्रकारकबोधं प्रति, संख्या आख्यातस्य अर्थः, संख्या तत्र विशेषणं भवति, प्रकारः भवति। एवञ्च शाब्दबोधे विशेष्यतया भानम् एकस्य। एवञ्च पचति इत्यत्र शाब्दबोधे धातोः अर्थः व्यापारः अस्ति, धातोः अर्थः फलमपि अस्ति, परन्तु आख्यातार्थः अस्ति कर्ता, आख्यातार्थः अस्ति संख्या, आख्यातार्थः कालः अपि अस्ति, तद्विषये पश्चात् प्रतिपादनमस्ति। इदानीम् आख्यातार्थसंख्यानिष्ठप्रकारतानुरूपितविशेष्यता कुत्र? आख्यातार्थसंख्यानिष्ठप्रकारतानुरूपितविशेष्यता आख्यातार्थकर्तरि। अतः आख्यातजन्य इत्यस्य अर्थः आख्यातार्थ, आख्यातार्थकर्तुः उपस्थितिः कारणं भवति आख्यातार्थसंख्याप्रकारकबोधं प्रति। एवञ्च आख्यातार्थसंख्यानिष्ठविशेषणता अथवा प्रकारतानुरूपित शाब्दबोधं प्रति आख्यातार्थकर्तुः उपस्थितिः हेतुः। तद्वत् पच्यते इत्यादौ यत्र कर्मणि प्रत्ययः अस्ति तत्र आख्यातार्थसंख्यानिष्ठप्रकारतानुरूपितविशेषतासम्बन्धेन शाब्दबोधं प्रति आख्यातार्थकर्मोपस्थितिः कारणम्। एवं कार्यकारणभावः अपि वक्तव्यः।